Sangeeta ji, please go ahead. Namaskaram. Welcome to the Oneness program by Indica Moksha. Today's session is an inquiry about Ita in Kathopanishad by Dr. Tulasi Kumar Joshi ji. We welcome Dr. Tulasi Kumar Joshi ji for this session. Let's start with a prayer. Vakratunda Mahakaya Suryakoti Samarprabha Nirvignam Kurume Deva Sarvakaryeshu Sarvada Ankikam Bhuvanam Yasya Vachikam Sarvavangmayam Aharyam Chandrataradi Tvam Namaha Satvikam Shivam. Before we start, let me introduce Dr. Tulasi Kumar Joshi ji. Dr. Tulasi Kumar Joshi ji is an assistant professor at the Department of Sanskrit in the Vasanta College for Women, Rajghat, Varanasi. He has had the rare opportunity to study Vyakarana, Nyaya and Vedanta from the eminent Acharyas such as Sri Purushottam Tripathi, Professor Rajaram Shukla, Sri Mani Dravid Shastrikar and Sri Hari Dyagude. He has completed PhD from the Banaras Hindu University, Varanasi. Guided by Professor Dhananjay Kumar Pandey, MA from the Banaras Hindu University, Varanasi, and Acharya in Shankara Advaita in the Sampurnananda Sanskrit College, University. Following the completion of his PhD, Dr. Tulasi Kumar Joshi joined Rashtriya Sanskriti Sansthan as guest faculty in Advaita Vedanta and their Guruvayur campus. He has delivered lectures on Vyakarana, Nyaya and Advaita Vedanta at the several Vyakarta Sabhas. He has been invited to several workshops, seminars and conferences and has published research papers in national and international journals. He has keen interest in yogic philosophy too. He is also an expert in the epistemological and metaphysical aspects of Indian philosophy. He devotes significant effort in conducting and practicing in traditional discourses on the Shastras. He has also prepared students for such discourses. He has been conferred with prestigious award of Suvarna Anguliyam from the Mahasannidhanam at Sringeri Sharada Peedam. Let us welcome Tulasi ji once again for the session. Tulasi ji, you can start. Am I audible? Yes, sir. Yeah. Gurur Brahma, Gurur Vishnur, Gurur Devo Maheshwaraha, Guru Sakshat Param Brahma, Tasmai Shri Gurave Namaha. Shankaram Shankaracharyam, Keshavam Badarayanam, Sutra Bhashya Kritau Vande Bhagavantau Punah Punah. Sadashiva Samarambham Shankaracharya Madhyamam, Asmadacharya Paryantam Vande Guru-Paramparam. Shri Guru Charana Kamalebhyo Namo Namaha. सर्वप्रथमम् अस्मिन् अद्वैत विषयम् आश्रित्य समायोजिते वैश्विक समारोहे माम् आह्वातुम् इंडिका मोक्ष इति संस्थां प्रति सादरं धन्यवादान् समर्पयामि। अस्मिन् प्रसंगे भगवत्पादीयं भाष्यम् आश्रित्य किंचिद् वक्तव्यमिति अहम् आदिष्टोऽस्मि। अतः तत् स्वीकृत्य ब्रह्मसूत्र भाष्यमाश्रित्य ब्रह्मसूत्रस्य प्रथमाध्यायस्य द्वितीय पादस्य द्वितीयम् अधिकरणं यत् अत्राधिकरणम् इति नाम्ना प्रसिद्धम् अधिकरणं वर्तते, तदधिकरणम् आश्रित्य यथामति यथाकालं किंचित् समुपस्थापयामि। अस्मिन् अधिकरणे सूत्रद्वयं वर्तते, अत्ता चराचरग्रहणात् प्रकरणाच्च इति।
अनेन अधिकरणेन किं निर्णीयते इति चेत् अस्य अधिकरणस्य प्रथमाध्यायस्थत्वात् एतदधिकरणीय विचार्य वाक्यस्य समन्वयः अपि अद्वितीये ब्रह्मणि क्रियते। अस्मिन् अधिकरणे कठवल्लीगतम् एकं वाक्यम् आश्रित्य तत्र च वाक्ये यत्पदेन प्रतीयमानस्य अत्तुः स्वरूपनिर्णयः कृतः वर्तते। तत् किञ्चित् यथामति समुपस्थापयामि। कठोपनिषदि प्रथमाध्यायस्य द्वितीयवल्याः अन्ते श्रूयते वाक्यमिदम्। यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनः मृत्युर्यस्योपसेचनं क इत्थावेद यत्र सः। अस्य वाक्यस्य सामान्यतः अर्थं पूर्वं वर्णयामि। ब्रह्म इत्युक्ते ब्राह्मणः, क्षत्रम् इत्युक्ते क्षत्रियः। उभे ब्रह्मक्षत्रे यस्य ओदनः भवतः, एवं मृत्युः यस्य उपसेचनं भवति, तादृशः यः सः कः तम इत्था, इत्था इत्युक्ते इत्थं कः वेद, यत्र सः प्रतिष्ठितः वर्तते तं कः वेद इति वर्तते। इतः पूर्वं नाविरतो दुश्चरितात् इत्यादिना मंत्रेण यः दुश्चरिताद् अविरतः स न वेद इति प्रतिपादितं वर्तते। तर्हि तादृशः नैव वेद, कः इत्था वेद, इत्थं कः वेद इत्युक्ते तं परमेश्वरं तादृशः अनधिकारी नैव वेद, नैव ज्ञातुमर्हति इति सामान्यतः अस्य वाक्यस्य प्रतिपाद्यः अर्थः वर्तते। अस्मिन् वाक्ये परं विचारणीयम् इदं वर्तते यत् यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनः मृत्युर्यस्योपसेचनं क इत्था वेद यत्र सः इत्यत्र ओदन शब्दः एवं उपसेचन शब्दः इति शब्दद्वय सूचितः कश्चित् अत्ता अत्र प्रतीयते। अत्ता नाम भोक्ता। सः भोक्ता कः? ब्रह्म क्षत्रयोः भोक्ता। ब्रह्म इत्युक्ते ब्राह्मणस्य, क्षत्र इत्युक्ते क्षत्रियस्य, उभयोः एवं मृत्युः यस्य उपसेचनं वर्तते, तादृशः अत्र भोक्ता कः इति अत्र विचार्यः विषयः वर्तते अस्मिन् अधिकरणे। यतोहि अतृत्वं भोक्तृत्वरूपम् अपि भवितुमर्हति, संहर्तृत्वरूपम् अपि भवितुमर्हति। इदानीं भोक्तृत्वरूपम् अतृत्वं ग्राह्यं वा, संहर्तृत्वरूपम् अतृत्वं ग्राह्यं वा, एतावता निर्णयः नास्ति इति कृत्वा तत्र भोक्तृत्वरूपमपि स्वीकर्तुं शक्यते। तर्हि यदि भोक्ता अत्ता इति स्वीक्रियते चेत् तथा सति यत्पदेन अत्र जीवस्यापि उपस्थितिः भवति, जीवस्यापि ग्रहणं भवितुमर्हति। तत्र अस्मिन् अधिकरणे भाष्ये संशयोपस्थापनावसरे किम अग्निः अत्ता
उत जीवः अत्ता उत परमात्मा अत्ता इति कोटित्रयं भाष्यकारैः समुपस्थापितं। तत्र पूर्वपक्षः अग्निः अत्ता भवति इति वा अथवा जीवः अत्ता इति वा पूर्वपक्षः वर्तते। तत्र मुख्यः पूर्वपक्षः जीवः अत्ता इति भवति। सिद्धान्तस्तु अत्र परमात्मा एव अत्ता इति अनेन अधिकरणेन व्यवस्थाप्यते। किन्तु ततः पूर्वं जीवः अत्ता अग्निः अत्ता इति पक्षस्य समुत्थितिः कथम् इति चेत् तत्र बृहदारण्यके श्रूयते अग्निरन्नादः इति। एवञ्च अन्नस्य अतृत्वेन अग्निरपि श्रुतः वर्तते इति कृत्वा किञ्च प्रकरणे अग्निरपि उपस्थितो भवति। तत्र सत्त्वमग्निं स्वर्गमध्येषि मृत्यो प्रब्रूहितं श्रद्दधानाय मह्यं स्वर्गलोका अमृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण इत्यनेन अग्नेरपि उपस्थितिः वर्तते। अग्निविषयकः प्रश्नः वर्तते। पुनश्च येयं प्रेते विचिकित्सा अस्तीत्येके नायमस्तीति चैके एतद्विद्यामनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः इत्यनेन जीवस्यापि उपस्थितिः वर्तते। एवं अन्यत्र धर्मादन्यत्रास्मात् कृतात् अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद इत्यनेन परमात्मनः अपि उपस्थितिः वर्तते। तस्मात् अतृत्वेन अग्नेरपि ग्रहणं भवितुमर्हति, जीवस्यापि ग्रहणं भवितुमर्हति, परमात्मनः अपि ग्रहणं भवितुमर्हति। उपस्थितत्वात् अतृत्वस्य च अग्ने श्रुत्यन्तरेण अग्नौ श्रुत्यन्तरेण प्रसिद्धेः अग्नेः अग्निरेव अत्ता इति भवतु इति एकः पूर्वपक्षः। तदनन्तरं जीवो वा अत्ता भवतु, जीवस्य भोक्तृत्वं तु प्रसिद्धमेव, अत्यन्तं प्रसिद्धं। श्रुतौ अपि तयोरन्यः पिप्पलं स्वादु अत्ति इति मुण्डकोपनिषदि भोक्तृत्वं प्रतिपाद्यते जीवस्य। तस्मात् अत्र अतृत्वेन जीवस्य वा ग्रहणं भवतु इति पूर्वपक्षः अत्र वर्तते। इदानीं सिद्धान्ते तु परमात्मनः ग्रहणं भवति इति अनन्तरं प्रतिपादयिष्यते। किन्तु अत्र पूर्वपक्षे इदं विचारणीयं यत् प्रकृते अतृत्वं भोक्तृत्वरूपं भवितुम् अर्हति न वा इति विचारणीयम्। यतोहि कथं पूर्वपक्षिभिः अतृत्वं भोक्तृत्वरूपम् इति उच्यते इति चेत् तत्र ओदनशब्दः श्रुतः वर्तते। ओदनशब्देन तत्प्रतिसम्बन्धी भोक्ता अत्र गृह्यते इति पूर्वपक्षिभिः उच्यते। किन्तु प्रकृते मंत्रे ओदन शब्दः मुख्यार्थकः नास्ति, किन्तु ब्रह्मक्षत्रयोः ब्रह्मक्षत्र शब्दाभ्यां सह ओदन शब्दस्य सामानाधिकरण्यं दृश्यते। तच्च सामानाधिकरण्यं न संभवति। तस्मात् अवश्यम् अत्र ओदन शब्दस्य गौणार्थत्वं वक्तव्यम्। एवञ्च उपचरितार्थः अयम् ओदन शब्दः। उपचरित ओदन शब्देन तत् प्रतिपाद्यः यः अर्थः तेन तत्प्रतिसम्बन्धी ओदन प्रतिसम्बन्धिनः भोक्तुरेव ग्रहणम् अत्र भवति इति वक्तुं
न शक्यते। यतोहि उपचरि यदि अयम् ओदन शब्दः मुख्यार्थः स्यात् तदा तत्प्रति संबन्धिनः भोक्तुः ग्रहणम् अत्र स्यादिति वक्तुं शक्येतापि, किन्तु ओदन शब्दः गौणार्थो वर्तते, मुख्यार्थः नास्ति। यदि उच्यते उपचरित ओदन शब्देनापि तत्प्रति संबन्धिनः भोक्तुः ग्रहणं भवितुम् अर्हति, यथा यस्य मृगया विनोदिनो मृगाः परनरपतयः इत्यत्र परनरपतिषु अमृगभूतेषु मृगशब्दस्य प्रयोगः वर्तते। तत्र मृगशब्दः उपचरितार्थकः वर्तते, तथापि मृगशब्देन तत् प्रतिसंबन्धिनः राज्ञः क्षत्रियस्य ग्रहणं यथा भवति तद्वत् उपचरितार्थकेन ओदन शब्देनापि तत्प्रतिसंबन्धिनः भोक्तुः ग्रहणं भवितुमर्हति इति चेत् तथा वक्तुं न शक्यते, यतोहि तथा नियमो नास्ति। यद् उपचरितार्थक शब्द प्रयोगे सति तत् तादृश शब्द प्रतिपाद्य मुख्यार्थ प्रतिसंबन्धिनः अर्थस्य ग्रहणं भवत्येव इति नियमो नास्ति। एवञ्च कथमिति चेत् त्वत्कृपाण भुजङ्गस्य क्षीरं विद्विषतां यशः इत्यत्र क्षीरपदम् उपचरितं वर्तते, गौण्यावृत्त्या प्रयुक्तम् अस्ति। एवञ्च अत्र कृपाणे पातृत्वं तत्प्रतिसंबन्धिनः क्षीरप्रतिसंबन्धिनः पातृत्वं न संभवति इति कृत्वा तत्प्रतिसंबन्धिनः अर्थस्य ग्रहणमत्र नास्ति। एवञ्च क्वचित् उपचरितशब्दस्थले तत्प्रतिसंबन्धिनः उपचरितशब्दप्रतिपाद्य मुख्यार्थप्रतिसंबन्धिनः अर्थस्य ग्रहणं दृश्यते, क्वचित् न दृश्यते इति कृत्वा अयं नियमः नास्ति यत् सर्वत्र तथा भवितुम् अर्हति। एवञ्च प्रकृतेपि ओदन शब्दस्य उपचरितार्थत्वात् तत्प्रतिसंबन्धिनः अर्थस्य ग्रहणं भवितुं नार्हति, तथा च भोक्तुलाभः अत्र न भवति। एवञ्च भोक्तुरेव अलाभात् कथम् अत्र अत्तुः भोक्तृस्वरूपत्वं स्वीकृत्य अत्ता जीवो भवितुमर्हति इति पूर्वपक्षिणामुपरि एषा शङ्का तिष्ठति, समुत्तिष्ठति। अस्यां शङ्कायां जातायां पूर्वपक्षिभिः एवम् उच्यते यत् इदं तु अवश्यम् अत्र सर्वैरपि स्वीकर्तव्यं यत् अस्मिन् मन्त्रे ओदन शब्दः गौणार्थकः वर्तते, न तु मुख्यार्थकः। ब्रह्मक्षत्रपदाभ्यां सह सामानाधिकरण्यं दृश्यते इति कृत्वा मुख्यार्थकत्वं तु ओदन शब्दस्य वक्तुं न शक्यते, इदं तु अवश्यं स्वीकर्तव्यं। तर्हि गौणार्थकत्वं वक्तव्यं चेत् इदं विचारणीयं यत् कं गुणम् आदाय ओदन शब्दस्य अत्र प्रवृत्तिः वर्तते। ओदन पदार्थे बहवः गुणाः दृश्यन्ते, द्रव्यत्वमपि दृश्यते, भोज्यत्वमपि दृश्यते, भोग्यत्वमपि दृश्यते, विनाश्यत्वमपि दृश्यते। एतेषु गुणेषु कं गुणमादाय ओदन शब्दस्य अत्र प्रवृत्तिः वर्तते इति विचार प्रसंगे इति विचार्यमाणे भोग्यत्व गुणमादाय अत्र ओदन शब्दस्य प्रवृत्तिः वर्तते इति पूर्वपक्षिभिः उच्यते। एवञ्च भोग्यत्व गुणमादाय यदा ओदन शब्दस्य प्रवृत्तिः तदानीम् अत्र तत्प्रति संबंधी अर्थः भोक्तैव भवितुमर्हति, न अन्यः। भोग्य प्रतिसंबंधी
भोक्तैव भवति नान्यः तस्मात् अत्र यत्पदेन कश्चित् अत्ता प्रतीयते कश्चित् भोक्ता प्रतीयते स च भोक्ता जीव एव न तु परमात्मा। इदानीम् अग्निपूर्वपक्षः यः वर्तते स तु अन्यथापि अग्निः अत्ता भवितुं नार्हति इति खण्डयितुं शक्यते, यतोहि अग्निप्रकरणम् अतिक्रान्तं वर्तते। किंच अग्नेः भोक्तृत्वं यद्यपि अग्निरन्नादः इति श्रुत्वा अन्नादत्वं प्रसिद्धं, किन्तु ब्रह्मक्षत्र भोक्तृत्वं अग्नेः प्रसिद्धं नास्ति। अतः अग्निपूर्वपक्षस्तु नैव संभवति। अतः तदर्थं महान् प्रयासः अपि भाष्ये न कृतः तस्य खण्डनार्थं। किन्तु जीवपूर्वपक्षस्तु तिष्ठति। ओदन शब्दस्य भोग्यत्व गुणमादाय प्रवृत्तेः तत्प्रतिसंबंधी भोक्ता जीवः भवितुम् अर्हति। ब्रह्मक्षत्रयोरपि भोग्यत्व संभवात्, जीवेन भोग्यत्व संभवात् अत्र जीवः भोक्ता भवितुम् अर्हति इति पूर्वपक्षः। तत्र शङ्काया पूर्वपक्षिणाम् उपरि कृता यदत्र उपचरित ओदन शब्देन तत्प्रतिसंबन्धिनः अर्थस्य ग्रहणं भवितुं नार्हति, तत्र तथा नियमो नास्ति इति यदुक्तं तत्पूर्वपक्षिभिः उच्यते तथा नास्ति। भवद्भिः यद् उदाहरणं प्रदर्शितं त्वत्कृपाणभुजङ्गस्य क्षीरं विद्विषतां यशः, अस्मिन् उदाहरणे तत्र यदुक्तं भवद्भिः अत्र तत्पातृत्वं कृपाणे न संभवति इति यदुक्तं, वस्तुतः अत्रापि आरोपित पातृत्वं कृपाणे वर्तते एव। क्षीरपदस्य उपचरितार्थकत्वेपि तत्प्रतिसंबन्धि पातृत्वं कृपाणे आरोपितं वर्तते। मुख्यं यद्यपि न संभवति तथापि आरोपितं पातृत्वं वर्तते। अतएव कृपाणस्य भुजंगत्वरूपणं तत्र कृतं वर्तते। एवञ्च आरोपित पातृत्वम् अस्ति तथा च तत्प्रतिसंबन्धी अर्थः तत्रापि प्रतीयते। एवं रीत्या प्रकृतेपि तत्प्रतिसंबन्धिनः भोक्तुः अत्र ग्रहणं भवितुम् अर्हति। एवं मृत्युर्यस्योपसेचनम् इत्यत्र उपसेचन पदमपि उपचरितार्थं वर्तते। तत्र कम गुणमादाय उपसेचन शब्दस्य प्रवृत्तिः इति चेत् अबाधकत्व गुणमादाय उपसेचन शब्दस्य प्रवृत्तिः। एवञ्च जीवस्य नित्यत्वात् मृत्युः तस्य भोगे बाधको न भवति इति कृत्वा मृत्युर्यस्य उपसेचनम् इति तत्र उक्तम्। अबाधकत्व गुणमादाय उपसेचन शब्दस्य प्रवृत्तिः तत्र भवति। एवं रीत्या संक्षेपेण इदानीं पूर्वपक्षः एवं स्थिरो भवति यत् अत्र यत्पदेन भोक्ता जीवः एव कश्चित् ग्राह्यः न परमात्मा। इदानीं सिद्धान्तः उच्यते, किन्तु ततः पूर्वं पूर्वाधिकरणे संभोग प्राप्तेरिति चेन्न वैशेष्यात् इति सूत्रे परमात्मनः भोक्तृत्वं निराकृतं वर्तते इति कृत्वा तदुपजीव्य अस्य अधिकरणस्य प्रवृत्तिः अस्य पूर्वपक्षस्य प्रवृत्तिः अस्ति इति कृत्वा उपजीव्योपजीवक भाव संगतिः पूर्वाधिकरणेन सह अस्य अधिकरणस्य वर्तते इति ग्रंथकारैः तत्र तत्र प्रतिपादितम्। इदानीं सिद्धान्तः कः इति चेत् अत्र परमात्मा एव भवितुम् अर्हति, न जीवः।
तदर्थं सूत्रद्वयं सूत्रकारैः अस्मिन् अधिकरणे लिखितं वर्तते। सूत्रद्वयम् उक्तम् अत्ता चराचर ग्रहणात् इति एकं सूत्रं, पुनश्च प्रकरणाच्च इति अपरं सूत्रम्। तत्र प्रथमसूत्रमादाय किञ्चित् विवृणोमि। अत्ता चराचर ग्रहणात्, अस्मिन् वाक्ये अत्ता परमात्मैव भवितुम् अर्हति। कुतः इति चेत् चराचर ग्रहणम् अत्र वर्तते। चराचर ग्रहणं नाम चरस्य अचरस्य च ग्रहणं वर्तते अस्मिन् वाक्ये। चराः नाम स्थावराः, अचराः नाम स्थावराः, चराः नाम जंगमाः। एवञ्च स्थावराणां जंगमानां च प्राणी सर्वेषामपि प्राणिनाम् अस्मिन् मन्त्रे ग्रहणं वर्तते, निर्देशः वर्तते इति हेतोः अत्र अत्ता सर्वस्य प्राणिनिकायस्य अत्ता भोक्ता जीवः भवितुं नार्हति। तस्मात् अत्र कश्चन अन्यः एव अर्थः प्रतिपादनीयः वर्तते। तत्र मन्त्रे तु यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनः इत्येव श्रुतं वर्तते। एवञ्च ब्रह्मपदं क्षत्रपदम् एतत् पदद्वयमेव श्रूयते, किन्तु सूत्रकारैः किमुच्यते? चराचर ग्रहणं वर्तते अत्र स्थावराणां जंगमानां च प्राणिनाम् अस्मिन् मन्त्रे ग्रहणं वर्तते। तत् कथम् इति चेत् अत्र ओदन शब्दः गौणार्थकः इति तु अवश्यं स्वीकर्तव्यमेव, किन्तु अत्र कं गुणमादाय ओदन शब्दस्य प्रवृत्तिः भवति इत्यत्र विचारः करणीयः। पूर्वपक्षिभिः भोग्यत्व गुणमादाय ओदन शब्दस्य अत्र प्रवृत्तिः प्रतिपादिता, किन्तु सिद्धांती किं वदति? ओदन शब्दः भोग्यत्व गुणमादाय अत्र न प्रवृत्तः, किन्तु विनाश्यत्व गुणमादाय अत्र प्रवृत्तो वर्तते। विनाश्यत्व गुणमादाय कथम् ओदन शब्दस्य अत्र प्रवृत्तिः इति चेत् वाक्यशेषे मृत्युर्यस्योपसेचनम् उपसेचन शब्द प्रयुक्तः वर्तते। तत्रापि मृत्युः उपसेचनम्, उपसेचनं नाम अस्माभिः भोजनकाले अन्नं भुज्यते, किन्तु केवलम् अन्नं न भुज्यते, अन्नेन सह दधि मिश्रित्य अथवा घृतं वा सूपं वा किञ्चित् मिश्रित्यैव अन्नस्य भोजनं क्रियते। तद् यत् मिश्रीयते तत्र अन्नेन अन्ने यद् मिश्रीयते अन्न भोजनार्थं यद् अन्ने यस्य मिश्रणं क्रियते तद् उपसेचनम् इति उच्यते। एवञ्च उपसेचनम् इत्युक्ते अन्यस्य भक्षणे सः हेतुः भवति, एवं स्वयमपि भक्ष्यमाणं भवति। उपसेचनं नाम अन्यादन हेतुत्वे सति स्वयमद्यमानत्वम् इति उपसेचनम् इत्यस्य अर्थः। एवञ्च अत्र मृत्युः उपसेचनम् इति उक्तं। मृत्युः कथम् उपसेचनम् इत्युक्ते मृत्युः किं करोति? इदानीं मृत्युः अन्यान् मारयति। यदा मृत्युः भवति चेत् यस्य मृत्युः तस्य नाशः भवति। एवं मृत्युः स्वयमपि नश्यति इति कृत्वा मृत्योः उपसेचनत्वम् उक्तं वर्तते। एवञ्च उपसेचन शब्दस्य अत्र मुख्यार्थस्तु ग्रहीतुं न शक्यते, किन्तु गौणार्थः एव ग्राह्यः। स च किं रूपः इत्युक्ते मृत्युपदसान्निध्यात् अत्र विनाश्यत्वरूपः एव गुणः अत्र ग्राह्यः। एवञ्च मृत्युः यस्योपसेचनं
इत्यत्र मृत्योः उपसेचनत्व कथनात् ओदन शब्देन अपि तत् सामर्थ्यात् मृत्युपद सान्निध्यात् अत्र ओदन शब्देन भोग्यत्व रूपः गुणः ग्रहीतुं न शक्यते, किन्तु विनाश्यत्व रूपः गुणः ग्राह्यः। एवञ्च ओदन शब्दस्य प्रकृते विनाशी इत्यर्थः। एवञ्च ब्रह्म च क्षत्रं च उभे विनाशी भवतः, यस्य विनाशी भवतः, विनाशी अथवा विनाश्यः भवतः। एवञ्च यत् कर्तृक विनाश कर्म ब्रह्म एवं क्षत्रम् एतत् उभयं भवति, तत् अत्र निर्दिष्टं वर्तते, यत् शब्देन उक्तं वर्तते। इदानीं विनाश्यत्वं यदा विनाश्यत्व गुणमादाय ओदन शब्दस्य प्रवृत्तिः इति मृत्युपसेचन पद सान्निध्यात् यदा निर्णीतं, तदानीं विनाश्यत्वं तु केवलं ब्राह्मणे क्षत्रिये केवलं तत्रैव नास्ति, अन्यत्रापि वर्तते, सर्वत्र वर्तते। अतः विनाशी सर्वः अपि पदार्थः, यद्यद् विनाश्यं तत् सर्वमपि ब्रह्म क्षत्र एतत् पदाभ्याम् उपलक्ष्यते। एवञ्च ब्रह्म क्षत्र पदम् अत्र विनाश्य जातस्य सर्वस्यापि विनाशी मात्रस्य उपलक्षणं भवति। तथा च सर्वस्य विनाश्यस्य यः विनाशकः, इदानीं यत्पदेन भोक्तुः ग्रहणं न भवति, जीवस्य ग्रहणं भवितुं नार्हति, यतोहि सर्वसंहर्तृत्वं जीवे न संभवति। सर्वसंहर्तृत्वं परमात्मनः एव लिंगं वर्तते इति कृत्वा अत्र यत्पदेन परमात्मनः सर्वसंहर्तृत्वरूप लिंगं लिंगानुसारेण यत्पदेन परमात्मनः एव ग्रहणं भवति, न तु जीवस्य इति अत्र निर्णीतो वर्तते। एवञ्च इदानीं प्रश्नः भवति यत् तयोरन्यः पिप्पलं स्वादुवत्ति अनश्नन्नन्यः अभिचाकशीति इत्यत्र अनश्नन्नन्यः इत्यनेन परमात्मनः अतृत्वं निराकृतं वर्तते, भोक्तृत्वं निराकृतं वर्तते। तर्हि कथम् अत्र अत्तापदेन अतृपदेन परमात्मनः ग्रहणं स्यात् इति शङ्कायां तत्र भाष्ये उक्तं। तत्र कर्मफलभोगस्यैव निराकरणं कृतं, किन्तु संहर्तृत्वस्य निराकरणं परमात्मनि नास्ति। परमात्मा तु विकारजातं सर्वम् अपि उपसंहरति, सर्वस्यापि कारणं वर्तते। इत्युक्ते सृष्टि स्थिति लय कारणत्वं परमात्मनः उपनिषत्सु सर्वत्रापि प्रतिपादितं वर्तते इति कृत्वा सर्वसंहर्तृत्वमिदं परमात्मनः एव लिंगं भवति। तथा च अत्र यत्पदेन परमात्मा एव ग्राह्यः, न तु भोक्ता ग्राह्यः। कश्चन जीवः, जीवरूपः कश्चन भोक्ता अत्र ग्राह्यः। एवं रीत्या अत्ताचराचर ग्रहणात् इति सूत्रेण अस्मिन् मन्त्रे ब्रह्मक्षत्रपदयोः चराचरोपलक्षणत्वात् तत्र ओदन शब्देन ओदन शब्दस्य विनाश मृत्युपसेचन पदसान्निध्येन विनाश्यत्व रूप गुणमादाय प्रवृत्तेः अत्र परमात्मनः एव अतृत्वेन ग्रहणं भवति, नान्यस्य इति प्रथमसूत्रेण निर्णीतं वर्तते। एवं द्वितीयसूत्रेपि प्रकरणाच्च इत्यत्रापि इदानीं प्रकरणम् अपि परमात्मनः एव
वर्तते अन्यत्र धर्माद् अन्यत्राधर्मात् अन्यत्रास्मात् कृताकृतात् इति अनंतर प्रकरणं परमात्मनः एव वर्तते। तत्र न जायते म्रियते वा विपश्चित् इत्यनेन परमात्मनः स्वरूपं निर्णीतं वर्तते इति कृत्वा प्रकरणेपि परमात्मा एव शीघ्रोपस्थितः वर्तते। तत्र शीघ्रोपस्थितिः परमात्मनः अनन्तरोपस्थितिः परमात्मनः वर्तते इति कृत्वा प्रकरणाच्च अत्र अत्ता परमात्मा एव भवितुम् अर्हति नान्यः इति अनेन अधिकरणेन निर्णीतं वर्तते। इदानीम् एवं रीत्या यदा इदानीं परमात्मा इत्युक्ते इदानीम् ईश्वरः, यत्पदेन ईश्वरः कारणात्मा, यः अव्यक्तपद माया शबलितं चैतन्यं यद् वर्तते तदेव अत्र यत्पदेन ग्राह्यं वर्तते। तच्च माया शबलितं चैतन्यं यत्र वर्तते तद् कारणात्मा यः ईश्वरः वर्तते सः यत्र वर्तते, सः कुत्र वर्तते इत्युक्ते तत् अध्यस्थं वर्तते शुद्धे चैतन्ये। तच्छुद्धं चैतन्यं कः इत्था वेद, इत्थं कः वेद, न कोऽपि। तादृशः यः दुश्चरितात् अविरतः वर्तते, पूर्वोक्त विशेषण युक्तः यः वर्तते सः इत्थं न वेद इति अस्य मंत्रस्य तात्पर्यार्थः वर्तते। एवंच शुद्धे ब्रह्मणि एव अस्य तात्पर्यं वर्तते इति कृत्वा समन्वयाध्यायस्य अनेन अधिकरणेन संगतिः अपि भवति। एवं रीत्या अयं यः पादः वर्तते तत्र अस्पष्ट ब्रह्मलिंगानां वाक्यानां अद्वितीये ब्रह्मणि समन्वयः कृतो वर्तते। पूर्वस्मिन् पादे तु स्पष्ट ब्रह्मलिंग वाक्यानां समन्वयः कृतः, अस्मिन् पादे अस्पष्ट ब्रह्मलिंग वाक्यानां समन्वयः कृतः वर्तते। अस्पष्ट ब्रह्मलिंगम् इत्युक्ते अत्र वाक्य श्रवणं यदा जायते, यस्य ब्रह्म च क्षत्रं च उभे भवत ओदनः मृत्युर्यस्योपसेचनं क इत्था वेद यत्र सः। इदं वाक्यं यदा श्रूयते तदानीं स्पष्टतया किमपि ब्रह्मलिंगं न अत्र प्रतीयते। किन्तु अत्र कथम अस्माभिः ब्रह्मलिंगस्य लाभः अस्माकं कथं जातः इति चेत् तत्र मृत्युपसेचन पद सान्निध्यात् अत्र ओदन शब्दस्य भोग्यत्व गुणमादाय प्रवृत्तिः नास्ति, किन्तु विनाश्यत्व गुणमादाय प्रवृत्तिः अस्ति। तथा च यदा विनाश्यत्व गुणमादाय प्रवृत्तिः तर्हि ब्रह्मक्षत्रपदेन असंकुचितानां सर्वेषामपि विनाश्यानां ग्रहणं भवति। ब्रह्मक्षत्रपदं तत्र सर्वस्यापि प्राणिनिकायस्य उपलक्षणं भवति, तत्र संकोचे प्रमाणं किमपि नास्ति इति कृत्वा सर्वस्य प्राणिनिकायस्य अत्र ब्रह्मक्षत्रपदाभ्यां ग्रहणं भवति। तथा च सर्वस्य विनाशकः सर्वस्य संहर्ता इति यत्पदेन लभ्यते, तथा एवं रीत्या अप्रत्यक्ष रूपेण सर्वसंहर्तृत्व रूपस्य ब्रह्मलिंगस्य लाभः अस्मिन् वाक्ये भवति इति कृत्वा इदं वाक्यम् अस्पष्ट ब्रह्मलिंगक वाक्यम् इति उच्यते। एवंच अस्य वाक्यस्य अद्वितीये ब्रह्मणि समन्वयः अस्मिन् अधिकरणे प्रतिपादितो वर्तते। एतावता अस्य अधिकरणस्य मुख्यः विषयः। अत्र महान् विचारः वर्तते मध्ये मध्ये पूर्वपक्षे एवंच सिद्धान्ते बहुत्र पुनः बह्व्यः आशंकाः सन्ति, तासां पुनः समाधानं कर्तव्यं भवति। किन्तु इदानीं समयस्य अल्पत्वात् अत्रैव संस्कृतं व्याख्यानं समाप्यते। इदानीं किञ्चित् आङ्ग्लभाषया यथामति किंचित अहम प्रतिपादयामि यदत्र मया उक्तम्। So I'll try to explain what I have said in today's
session. So today I have selected one adhikarana of Brahma Sutram, Brahma Sutra Bhashyam. In Brahma Sutram there are 4 chapters. In the first, in each chapter there are 4 padas. So in the first chapter, which is called Samanvaya Adhyaya, where Samanvaya is propounded, Samanvaya of the sentences of Upanishads into Paramatma, in Parabrahma. So basically, all the sentences, the chief subject matter of all the Upanishads is Paramatma. How the Paramatma is propounded in Upanishad, that is there in the Samanvaya Adhyaya. So in this Samanvaya Adhyaya, the second pada is there. In that pada, the second adhikarana, which is called Atradhikarana, that was the subject matter of my talk. In that Atradhikarana, one sentence from Kathopanishad is taken. That sentence is, one mantra is taken from Kathopanishad. That mantra is Yasya Brahmacha Kshatrancha Ubhe Bhavata Odanaha Mrityur Yasya Upasechanam Ka Itha Veda Yatra Saha. In this mantra, Yasya Brahmacha Kshatrancha Ubhe Bhavata Odanaha. Odana means rice. So Brahma and Kshatra. Brahma means Brahmana and Kshatram means Kshatriya. Even Brahma, Brahmana and Kshatriya both are rice, for whom the Brahmana and Kshatriya both are rice. Like that it is said in this mantra. And Mrityu means death. Death is Upasechanam. Upasechanam, I don't know the exact word for Upasechanam in English, but Upasechanam means like we do not eat rice only. We add something like curd or ghritam or something. So the thing which we add is called Upasechanam. So the Mrityu, the death, is said as Upasechanam here. And the Brahmana and Kshatriya both are said as rice as here. And one eater is there. Eater or enjoyer. We can also say enjoyer. One enjoyer is there. One eater is said here. Who is that eater? Who is that? What is the nature of that eater? Who is that eater is the subject matter of this adhikarana. So in the Purva Paksha, the Purva Pakshi says that the eater is Jiva. Because Jiva is enjoyer, it is famous in the Upanishad and in this Loka also. It is famous that Jiva is enjoyer. So that's why the Purva Pakshi says that here Odana means Bhogyaha, means the object of enjoyment. Here the Odana, the word Odana is actually all the words have many significatory functions in them. Sometimes what happens, the primary taking the primary significatory function, the word is uttered. But here Odana is not said
taking the primary significatory function, but the secondary significatory function is taken here. Because Brahma and Kshatram both cannot be rice. We cannot say Brahman is rice, Kshatram is rice, because rice is something else and Brahma is something else, Kshatram is something else. So both cannot be rice, cannot become rice. So the word rice, Odana, is said here. That's why the Odana doesn't mean rice here. Rice is the primary significatory meaning, significatory meaning of the word Odana. The primary meaning or Mukhyartha of Odana, rice. But here we cannot take that primary meaning. So the secondary meaning is taken. What is the secondary meaning of the term Odana or Gauna Artha? What is the Gauna Artha of the term Odana here? That is Bhogya. Because Odana, rice, we eat. So that is the object of Bhoga or enjoyment or Bhoga. So that's why the Odana, the word Odana is said here to propound the meaning Bhogya. Even Tathacha. So the Brahmana and Kshatriya is Bhogya. So who is the Bhokta of Brahmana and Kshatriya? Who is the enjoyer of Brahmana and Kshatriya? So Purupakshi says that the enjoyer of Brahmana and Kshatriya is Jiva. But in this Adhikarana, it is propounded that the in this sentence, the Bhokta is not Jiva, but here the Paramatma is Atta or Bhokta, enjoyer. How? So what Siddhanti says is, here it is true that the word Odana is not said to propound the primary meaning of the term, but secondary meaning only. But what is that secondary meaning? How to decide the meaning of the Odana Shabda? Siddhanti says that in the end of the mantra, in the last sentence of the mantra, Mrityur Yasyopasechanam, here Mrityu is taken as Upasechanam. So Upasechanam, Mrityu also cannot be the Upasechanam directly. Because Upasechanam, the primary meaning of Upasechanam is something else. Then Mrityu cannot be Upasechanam. So here also Upasechanam means something else we should take. And then Mrityu, this word is taken there. That's why, because of the Samabhivyahara of Mrityu Pada, Mrityu word, the Odana is here in this sentence. The Odana doesn't refer to Bhogyatva, Bhogya, the meaning Bhogya, but the Odana word refers to Vinashya. Because of the concomitance of the word Mrityu, Sahacharya of the word Mrityu. So here the Odana is, Odana stands for Vinashya, destroyable things. So Odana means destroyable. So not only the Brahmana and Kshatriyas are destroyable, but all the things are destroyable except Brahman. So here, by these two words, Brahmana and Kshatriya, we in this Adhikarana, all the Charachara Grahanam Vartate. Means all the Chara and Achara Prani is taken from these two words, Brahma and Kshatra. Because Odana means here the thing which is destroyable.
the destroyability is not there only in Brahmana and Kshatriya. Destroy all the charachara things are destroyable. So that's why here Yasya, who is the destroyer of all the things, like that the intended meaning of this sentence is propounded. So who is the destroyer of all the meaning, all the things, that is who is the destroyer. Then the destroyer of all the things, Sarva Samharta, is the characteristic of Ishvara. So that's why here the Ishvara is taken, not Jiva. Ishvara is propounded in this mantra, not Jiva. So like that, in this Adhikaranam, taking this Kathopanishad Vakyam, the intended meaning of this mantra is propounded by Shri Bhagavadpada Shankaracharya. So having said this, I offer my pranams to Bhagavadpada and all the listeners and the organizer of this event. Thank you very much. Pranam. Thank you, Tulasi ji. Thank you very much for that wonderful session. And we don't have any. I think we have one question. If there is any question, then one question which has come. Yeah. Two questions now. The one question is, the words Brahma and Kshatra are used in the sense of Brahmins and Kshatriyas, Varna, or some other meaning is intended? No, here, as far as my understanding and as I have seen in the commentaries of this mantra, the Brahma, the primer meaning, the Brahma stands for, here in this particular mantra, the word, the term Brahma stands for Brahmana, and the Kshatram stands for Kshatriya. These are the Varnas, Brahmana and Kshatriya. There are 4 Varnas according to Vedic systems. So these 2 Varnas are taken here, Brahmana and Kshatriya. But the intended meaning is not that. As I have said, the word Brahma and Kshatra don't stand for Brahmana and Kshatriya only here, but Charachara Grahana, all the creatures are taken here by these 2 words, Brahma and Kshatra. One more question, Tulasi ji. Yes, ma'am. Any specific reason for selecting this verse of Kathopanishad for your lecture? No, not any specific reason. All the in Upanishads, the sentences, the intended meaning of all the sentences is Paramatma only, Brahman only. So this sentence also stands for Paramatma. So I have no specific reason that why I have selected. I can't say. So this is one more question. Is it okay, Mr. Nitin, to ask? Yes, go ahead. There's one Sanskrita question also, Tulasi ji. Sir. You can just check it in the Q&A box and answer that also. 1 second. So one question is it Layakaranam being pronounced here? Is it Layakaranam being pronounced here? Yes, Layakaranam, Sarva Samhartritvam. Laya, Laya, Sarva Laya Karanatvam. Laya Karanatvam eva Samhartritvam. That is propounded here. Yes. Sarva Samhartritvam.
So in Sanskrit there is something written here. Yatha Katha Upanishad Shloka 12. Atmanah Vak Manasa Netrena Va Praptum Na Shakyate. Kathamanyatha Sakshat Kartum Shakyate. Kim Brahma Buddhya Pratiyamanam Bhavet. Udaharana. Satyam. Tatra Avang Manasa Gocharatvam Brahmanah Uttam Vartate. किंतु श्रोतव्य श्रुतिवाक्येभ्यः मंतव्यश्चोपपत्तिभिः इत्यादि श्रुतिरपि वर्तते। इदानीं यद्यपि मनसः अयं विषयो नास्ति इति उपनिषत्सु प्रतिपादितं वर्तते, तथापि कीदृशस्य मनसः इति चेत् असंस्कृतस्य मनसः। असंस्कृतेन मनसा ब्रह्म ज्ञातुं न शक्यते, संस्कृतेन तु मनसा ब्रह्म ज्ञानं भवति। संस्कृतं मनः इत्युक्ते मनसः संस्कारः श्रवण मनन निदिध्यासनैः संस्कृतं यदा भवति मनः, तदानीं तादृशेन संस्कृतेन मनसा ब्रह्म ज्ञातुं शक्यते। ब्रह्मज्ञानम् इत्युक्ते तत्र मनोवृत्तिरेव भवति। तत्त्वमसि इत्यादि वाक्येन मनसः अखण्डाकारा वृत्तिः जायते। सा वृत्तिः मनसः परिणामः एव। एवञ्च ब्रह्मज्ञानं मनसा एव भवति, तत्र सन्देहो नास्ति। मनः नास्ति चेत्, अन्तःकरणं नास्ति चेत् ब्रह्मज्ञानं न भवति। यतोहि ब्रह्मज्ञानम् इत्युक्ते मनोवृत्तिः, सा च वाक्येन तत्त्वमसि इति वाक्येन जायते। एवञ्च मनसा न ज्ञायते इति नास्ति, असंस्कृतेन मनसा न ज्ञातुं शक्यते इत्यत्र तात्पर्यं वर्तते। यदि मनः संस्कृतमस्ति चेत् श्रवण मनन निदिध्यासनैः यदा संस्कारो वर्तते मनसः, तदानीं संस्कृतेन मनसा तदेव ब्रह्मतत्त्वं ज्ञायते इति प्रतिपादितं वर्तते। यदि भवतां शंका यदि इतोपि अस्ति चेत् वक्तुं शक्यते। अन्येपि प्रश्नाः सन्ति वा? Are there other questions? There are one or two more questions. In Brahma Sutra, does the concept of Ishvara's consciousness without samashti, what is it? One second. Samasti manas. Samashti manas. Samashti manas. In Brahma Sutra, does the concept of Ishvara is consciousness without samashti manas? Yeah, we can say Ishvara means Maya Shabalitam Brahma, Maya Shabalitam Chaitanyam. So Ishvara actually doesn't need Manas. Ishvara has Maya to do everything whatever is done by Manas. So the Sankalpa and Ichha, desire, everything happens because of Maya. So Ishvara doesn't need Manas. So there is no Manas for Ishvara, I think. And Samashti Manas is there for Hiranyagarbha. Hiranyagarbha has Manas. So Hiranyagarbha is the Jiva. So whenever the Manas is attached with Chaitanyam, that Chaitanyam is called Jiva. So Ishvara doesn't have Manas. So, and it doesn't need also, because all the functions are done by Maya only. So there is no requirement for Manas. When Manas is attached, it is called Jiva. So Hiranyagarbha, the first Jiva is called Hiranyagarbha. He has the Samashti Mana. We all have Vyashti Manas. The Samashti Manas is there for Hiranyagarbha. That is the first Jiva. Because of Manas only, we are called Jiva. If Manas is not there, we are no more Jiva.
we will all become Ishvara or Brahman. So because we are having manas, that's why all the means ahankara and all the ignorances are there because of manas. So Ishvara doesn't have manas. Yeah. I think It is a consciousness without samashti manas. It is a consciousness which is which has maya also in it, because we explain Ishvara as the Karanam, creator or destroyer or protector. So this these all functions cannot happen in the pure consciousness, because the pure consciousness is nishkriya. There is no action, there is nothing. So Maya is required. So the Maya Shabalitam Chaitanyam is called, the Chaitanyam which is with Maya is called Ishvara. Mayopahitam Chaitanyam. That is also called Avyakta, Karanam, Karana Brahma. These all names are there for Ishvara. So, such a wonderful session, and after listening to this session, my true and humble prayer that each children, all the coming generation, get a chance to learn our Sanskrit language actually, so that they can be more, they can understand and imbibe the culture and the tradition. Before we could conclude, we'll just we have a session in the evening, 7 p.m. to 8 p.m. and the topic is Brilliance in Shankara's Dakshinamurti Stotram by Sri Ravishankar Gundalapalliji. And we will conclude with a small prayer. Kayena vacha manasendriyirva buddhyatmanava prakride swabhava karomi yatyat sakalam parasmai narayanayati samarpaya. So thank you Tulasi ji once again for this wonderful session.